ज्रसायकसः ओजः पुष्यति विश्वामानुषक् साह्यमदा समार्यन् त्वया युजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेव स देवो मन्युरुः तवरुणो जातवेदाः मन्युम् विषायीरते मानो शीर्याः पाहिनो मन्यो तपसा सजोषाः अभ्रीः मन्यो तपसस्तवीयान् तपसा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वापसून्याभारात्पन्नाः त्वम् हि मन्यो अभिभूत्योजा स्वयम्भोर्भ्रमो अभिमातिशाह निःसह निःसह वन्नस्मा स्वजः प्रदानौ सुधेहि अभागः सन्न बपरेतो अस्मितवक्रत्वादभिषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जीहिलाहम् स्वतनोर्बलदेयायमेहि मयन्ते अस्म्यपमे ह्यर्वान् प्रादीचीनः साहुरे विश्वधायः मन्यो वज्रिन्नभिमामावृत्स्वहना वदस्योन्द्रतपोऽध्या प्रेहि दक्षिणतो भव मेधा वृत्राणि जङ्घन बभूरि जवामीते धरणम् मध्व अग्रमुभ उपां सुप्रथमपि भव त्वया मन्यो सरथमरुजन्तो हर्षमानासो कृषितमरुत्वः तिक्मेष वायुध संशिशान अभिप्रयन्तु नरो अग्निरूपाः अग्निरेव मन्यो त्विषितः सहस्वसेनानीर्णः सहुरे भूतये धी हत्वा यशत्रून् विभाजस्वमेतवजोऽभिमानो विवृधो नुरस्व सहस्वमन्यो अभिमाति भस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पादो नन्वारो रुद्धे वशी वशम् नयस एकजत्वम् एको बहु नमसि मन्यवीलितो विषम् विषयुधये संशीषाधी अवृत्तरुत्वया युजा भयन्त्यमन्त्रम् घोषम् विजयाय कृण्महे विजय जगदिन्द्रायमानव ब्रव अस्माकम् मन्यो अधिपभवेह प्रियन्ते नाम सहुरे कृणीमसि विद्मारमुत्संयत बभूथ आभूत्या सहज वज्रसायक सह बिभर्ष्य विभूतमुत्तरम् कृत्वा नो मन्यो सह मेद्येधिमः धनस्य पुरोहूत संसृजि संसृष्टम् धनामुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः ध्रियम् तथा न हृदयेषु शत्रवः पराजितासो अपनिलायन्ता
Dhanvana ka dhanvana jinjaye ma dhanvana tivra samado jaye ma dhanushatro rapaka mangrana dhanvana sarva pradisho jaye ma yana nidhaye nidhaye rthinam Shri Venkata Nivasaya Shri Nivasaya Mangalam
bhavayami gopalabanam manasevitam tatpadam chintayeyam sada bhavayami gopalabanam manasevitam tatpadam Gopalabalam manasevitam tatpadam
ராம சீதா ராம Yeah, it is.